ह्रीं श्री दुर्गायै देवतायै नमो नमः ॐ जातवेदसे सुनवमसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तमाग्निवर्णं तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गं देवी गुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानप्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुला न उर्विभवतु कायतनयायशायोः वेश्वानिनो दुर्गः जातवेदसिन्धुं न नाभादुहृताति पर्षि अग्ने अत्रिवन्मनसा गृणानो स्माकं बोध्यवितत्तनुन्नाम् प्रीतनाजितगुंसह मानमोग्रमाग्निगुं हुवेम परमात्सथस्तात् स नः पर्षदति दुर्गाणि विश्वक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीर्यो अध्वरेषु स नच्छहोत्तन्नव्यश्च सत्सि स्वं च अग्ने तनुवं पिप्रजस्व स्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसंचरेम नाकस्य पृष्ठमविसंवसानो वैष्णवीं लोक इह मादयन्ताम् ॐ कात्यायन्याय च विद्महे कन्याकुमार्यै धीमहि तन्नो दुर्गा प्रचोदयात् ॐ कात्यायन्याय च विद्महे कन्याकुमार्यै धीमहि तन्नो दुर्गा प्रचोदयात् ॐ कात्यायन्याय च विद्महे कन्याकुमार्यै धीमहि तन्नो दुर्गा प्रचोदयात् ॐ शान्ति शान्ति शान्तिः।